कार्यशालायाः व्याख्यान श्रृंखलायाः संयोजकः डॉक्टर अखिलेश कुमार द्विवेदी महोदयानामपि अहं स्वागतं करोमि। एवं च अस्यां व्याख्यान श्रृंखलायां ये समवेताः सन्ति आचार्याः, उपाचार्याः, छात्राः, शोधच्छात्राः, तेषां तासां च समेषाम् अहं पौनः पुन्येन अस्मिन् कार्यक्रमे हार्दं स्वागतं, वन्दनम्, अभिनन्दनं च करोमि। कार्यक्रमस्य शुभारम्भं भवति वैदिक मंगलाचरणेन। तदर्थं डॉक्टर प्रणव कश्यप महोदयान् निवेदयामि। हरि ओम। स्वादिष्ठया मदिष्ठया पवस्वसो मधारया इंद्राय पातवे सुतः रक्षोहा विश्वचर्षणीरभियो निमयो हतम् द्रोणा सधस्थमासदत पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टु धिया वसुः चोदयितिरिसुन्द्रितानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती महोवर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति। हरि ओम। धन्यवादाः प्रणव महोदयाः। सम्प्रति लौकिक मंगलाचरणाय डॉक्टर अनिरुद्ध कुमार त्रिपाठी वर्यः निवेदयति। अनिरुद्ध महोदयः अस्ति? आम्। आम्। स्तम्भाभ्यन्तरगर्भभावनिगद व्याख्यात तद वैभवो यः पाञ्चानन पाञ्चजन्य वपुषा व्यादिष्ट विश्वात्मतः प्रहरादाभिहितार्थ तत्क्षणमिल दृष्ट प्रमाणः हरिः सोऽव्याद्वः शरदिन्दु सुंदर तनुं सिंहाद्रिचूडामणिः। धन्यवाद त्रिपाठी वर्यः। अस्माकं व्याख्यान श्रृंखलायाः संयोजकः डॉक्टर अखिलेश कुमार द्विवेदी महोदयः आचार्याणाम् अतिथीनां स्वागतम् एवं च कार्यक्रमस्य भूमिकां प्रस्तोतुं निवेदयामि। डॉक्टर अखिलेश कुमार द्विवेदी महोदय। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। महतामोदस्य विषयः यद् अस्माकं विश्वविद्यालये महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालये संस्कृत शिक्षण प्रशिक्षण ज्ञान विज्ञान संवर्धन केंद्र पक्षतः अयं कार्यक्रमः संस्कृत सप्ताह समारोहः इति कार्यक्रमः जायते। कार्यक्रमस्य अद्य पंचमः दिवसः। व्याख्यान श्रृंखलायाः अद्य तृतीयं पुष्पं वर्तते। अद्य अस्माकं विषयः वर्तते भारतीय ज्ञान परंपरायाः मूलं संस्कृतम्। अत्र विश्वविस्तृताः ख्यातलब्धयः विद्वांसः अस्माकं मध्ये विराजन्ते। प्रोफेसर सुकांत कुमार सेनापतिः, माननीयः कुलपतयः सोमनाथ संस्कृत विश्वविद्यालयस्य वेरावलस्थ अयं विश्वविद्यालयः गुजरात प्रान्ते वर्तते। कार्यक्रमे वयं प्रतिदिवसं संस्कृत पक्षं स्वीकृत्य संस्कृत विषयान् स्वीकृत्य शास्त्राणि अधिकृत्य कार्यक्रमः अस्माभिः क्रियते एव। यः संस्कृत दिवसः जातः। संस्कृत दिवसे वेद पूजनादिकं जातम्। अद्य तत्र व्याख्यानपक्षः एकं कार्यं प्रचलति। अन्यः प्रशिक्षण वर्गे तु छात्राः तत्र प्रतियोगिता इत्यादिकं कुर्वन्ति। एवमेव कार्यक्रमद्वयं जायते। आभास मंडले अयं कार्यक्रमः वर्तते। कार्यक्रमेऽस्मिन्
अध्यक्षतां कुर्वद्भ्यः श्रीमद्भ्यः विजय कुमार सी जी महाभागेभ्यः अहं धन्यवादं प्रयच्छामि यत् ते अवसरं कल्पितवन्तः। अस्माकं विश्वविद्यालयस्य कुलपतयः सन्ति। अस्माकं मध्ये मुख्यातिथ्य रूपेण विराजमानाः आचार्याः विश्वविस्मृताः सन्ति। तेषाम् अहं परिचयं कारयामि, हार्दम् अभिनन्दनं कारयामि। ते दर्शनशास्त्रस्य चञ्चरीकाः सन्ति, शास्त्रैकनिष्ठापरायणाः सन्ति। ते विद्यावारिधि इति परीक्षां राष्ट्रीय संस्कृत विद्यापीठ तिरुपतौ इति कृतवन्तः। इतः पूर्वम् आचार्यः सर्वदर्शन विषयं स्वीकृत्य 1994 इत्यस्मिन् सत्रे कृतवन्तः। MA संस्कृत साहित्ये श्री वेंकटेश्वर संस्कृत विश्वविद्यालय तिरुपतौ इति कृतवन्तः। उत्तीर्य अनन्तरं इतः पूर्वम् अद्वैत वेदान्तं स्वीकृत्य आचार्य पदवीं धृतवन्तः। अद्वैत वेदांतं स्वीकृत शास्त्री एते कृतवन्तः। वस्तुतः एते अद्वैत वेदान्तिनः सन्ति। प्रशासनानुभवः अपि एतेषां पार्श्वे प्राचुर्येण वर्तते। एते निर्देशकाः आसन् केन्द्रीय संस्कृत विश्वविद्यालयस्य तत्र एकलव्य परिसरस्य अगरतलायाम् एते निर्देशकाः आसन्। दूरस्थ शिक्षायाः निर्देशकाः केन्द्रीय संस्कृत विश्वविद्यालय नवदेहली। परीक्षा नियंत्री रूपेण अपि कार्यं कृतवन्तः। राष्ट्रीय संस्कृत संस्थान नवदेहल्याम् अनेकानि कार्याणि साधितवन्तः। विभागाध्यक्ष पदमपि स्वीकृतवन्तः। एतेषां सान्निध्ये तत्र BOS अध्ययन मंडलस्य कार्यमपि जातं। श्री जगन्नाथ संस्कृत विश्वविद्यालय पुरस्थे। अनन्तरं काशी हिंदू संस्कृत विश्वविद्यालय अध्ययन मंडले एते सदस्याः आसन्। माध्यमिक शिक्षा मंडल ओडिशा इत्यत्रापि एते तत्र सदस्यत्वेन कार्यं निर्वहन्तः आसन्। विद्या परिषदि राष्ट्रीय संस्कृत विश्वविद्यालय एते सदस्यत्वेन मार्गदर्शनं कृतवन्तः। अध्यक्ष रूपेण आदर्श संस्कृत महाविद्यालय मणिपुर इति एते नेतृत्वं कृतवन्तः। एतेषां 10 ग्रन्थाः सन्ति। तेषां नामानि अहम् अत्र उच्चारयामि। तत्र दर्शन समीक्षा, शाङ्करनये लोकन्यायाः, दर्शन सेवा, सुकांत कथाविलासः, दार्शनिक निबन्धाः, शङ्कावनम्, अद्वैत सिद्धिः, ब्रह्मसूत्र तात्पर्य निर्णयः। एतेषां 10 ग्रन्थाः सन्ति। 9 संपादित ग्रन्थाः सन्ति। 5 शोध निबन्धाः सन्ति। 20 शोध छात्राणि साम्प्रतं ते शोध पदवीं धृतवन्तः। एतेषां मार्गदर्शने ते छात्राः शोधं कृतवन्तः। साम्प्रतम् एते वेरावलस्थ श्री सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतयः सन्ति। तत्र नेतृत्वं कुर्वन्ति। नेतृत्वदक्षाः सन्ति। एतेषां सान्निध्ये वयं धन्यताम् अनुभवामः। एतेषां वयमद्य व्याख्यानं श्रोष्यामः इति अस्माकं कृते उपकाराय अहं भवतां हार्दं स्वागतम् अभिनन्दनं व्याहरामि। अस्माकं मध्ये विश्वविद्यालयस्य कुलपतयः कुलगुरवः सन्ति। प्रोफेसर विजय कुमार सीजी महाभागाः। एते व्याकरणादि शास्त्रेषु निरन्तर चिन्तन तत्पराः, सुचारु प्रशासन संचालने दक्षाः। भवतामेव सान्निध्ये इदं कार्यं जायते। अहं भवतां हार्दं स्वागतम् अभिनन्दनं व्याहरामि। अस्माकं विश्वविद्यालयस्य तत्र नैके विभागानाम् अध्यक्षाः। तत्र संस्कृत साहित्य विभागस्य, विशिष्ट संस्कृत विभागस्य, ज्योतिष विभागस्य, शिक्षा शास्त्र विभागस्य
तेषामहं हार्दं स्वागतं प्रकटयामि। अस्माकं कार्यक्रमे संबद्ध संस्कृत महाविद्यालयस्य आचार्याः प्राचार्याः सन्ति। अहं भवतां हार्दं स्वागतं व्याहरामि। अत्र नागरिकजनाः अपि सन्ति। अहं भवतामपि हार्दं स्वागतं व्याहरामि। अस्माकं मध्ये तत्र अस्माकं मणयः छात्राः सन्ति, शोधच्छात्राः सन्ति। भवतामहमपि अस्मिन् याज्ञे कर्मणि स्वागतं व्याहरामि। धन्यवाद। तत्र एतेषां विदुषां श्रोतुं वयं तत्र उपविष्टाः आसम् इत्युक्त्वा अहं विरमामि। जय नमो नमः। धन्यवादाः महोदयाः। सम्प्रति अस्माकं मध्ये ये व्याख्यान प्रदातुं विराजमानाः वर्तन्ते तर्ककर्कश विचार चातुर्यधुरीणाः संस्कृत शास्त्र परंपरा संरक्षण तत्पराः परम श्रद्धेयाः आचार्याः सुकांत कुमार सेनापति महोदयाः सादरं प्रार्थये व्याख्यानं प्रदातुम्। आचार्यचरणं। सर्वेभ्यो नमो नमः। गजवदनम् अचिन्त्यं तीक्ष्णदन्तं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुवर्णं पशुपतिसुतमीशं विघ्नराजं नमामि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृत सप्ताहे अस्मिन् उज्जयिनीस्थ महर्षि पाणिनि वेद विद्या संस्कृत विश्वविद्यालयस्य आदरणीयाः विद्वन्मूर्धन्याः वैयाकरणकेसरिणः आचार्याः श्रीजी मेनन महोदयाः तेषां विश्वविद्यालयस्य विविधशास्त्रेषु कृतश्रमाः शास्त्रकानन पञ्चाननाः सर्वेपि संस्कृतम् अध्यापकमित्राणि तस्यैव विश्वविद्यालयस्य नित्यं जिज्ञासव वर्धिष्णवश्च छात्राः आदौ अहं संस्कृतसप्ताहस्य अस्मिन् आयोजने भवतः सर्वान् अभिनन्दामि। भवतः सर्वेषाम् अभिवन्दनं च करोमि। भवन्तः मां द्विपदं वक्तुम् अवसरं दत्तवन्तः इत्यतः कृतज्ञतामपि आविष्करोमि। विषयः चिन्तनीयः वर्तते मित्राणि। भारतीय ज्ञानपरम्परायाः मूलं संस्कृतम्। अत्र अंशचतुष्टयम् अस्माभिः चिन्तनीयम्। प्रथमं किं नाम भारतं, द्वितीयं ज्ञानपरम्परा, ज्ञानं, तृतीयं परम्परा, पुनः भारतीय ज्ञानपरम्परा इति विशिष्य अस्याः परिभाषायाः तात्पर्यं किम् इति। अस्मिन् संसारे अमूलं किञ्चित् न भवति। सर्वस्यापि कार्यप्रपञ्चस्य कार्यजातस्य वस्तुमात्रस्य यत्किञ्चित् कारणम् अस्ति एव। तथै कार्यकारणात्मना सम्पृक्त अयं संसारः वर्तते। अस्मिन् संसारे यानि वस्तूनि सन्ति, यानि द्रव्याणि सन्ति, ये पदार्थाः वा सन्ति, ते सर्वेपि येन केनापि कारणेन सम्बन्धाः सन्ति। अतः भारतीय ज्ञानपरम्परायाः मूलं संस्कृतम् इति यत् शीर्षकम् अस्माभिः चिन्तितं तत् योग्यतरं वर्तते। अस्तु, किमिदं भारतं? भाशब्द ज्ञानपरकं प्रकाशपरकम् अर्थं बोधयति। रतम् इत्यत्र विशेष अनुरागः अर्थं चिन्तयति, सूचयति। एवं च यस्मिन् राष्ट्रे सर्वेपि जनाः अथवा यस्मिन् राष्ट्रे ये जनाः निवसन्ति तेषां सर्वेषां ज्ञानस्वरूपे प्रकाशस्वरूपे आत्मनि परमेश्वरे विशेष अनुरागः वर्तते।
अतः यस्मिन् देशे भगवती सुमहति प्रीति वर्तते सहजतया तद्देशं भवति भारतम्। तद् भासदस्य ज्ञानमेव हृदयं यस्य राष्ट्रस्य विवेकस्य वाणी यस्य राष्ट्रस्य ज्ञानं वर्तते तदेव अस्ति भारतम्। यस्य राष्ट्रस्य मूलमन्त्रः प्रणवरूपः ओङ्कारः, यस्य राष्ट्रस्य जनाः पुनर्जन्म सिद्धान्ते अखण्डं विश्वासं स्थापयन्ति, यस्मिन् राष्ट्रे हिंसायाः सुतरां निन्दनं भवति तदस्ति भारतम्। अतः भारतं किञ्चित् विशिष्टमेव राष्ट्रं विश्वे इति निश्चप्रचम्, अत्र संशयः नास्ति। पुनः भौगोलिकदिशा विविधैः शिष्टैः आचार्यैः बहुधा वर्णनं कृतमेव वर्तते। हिमालयादारभ्य इन्दुसरोवरपर्यन्तं यः देशः देवैः निर्मितः तदस्ति भारतमिति अस्माकं स्मृतिषु उपलभ्यते। यस्य देशस्य सकल आधारो वेदः, गीता विज्ञानरूपिणी, रामायणं समाजस्य आदर्शरूपं तादृशं राष्ट्रं भवति भारतम्। पुनः यस्य राष्ट्रस्य राजा प्रजानां सुखाय स्वहितं विहाय स्वसुखम् अविगणय स्वभार्याम् अविचिन्त्य क्षणमपि दुःखम् अविगणय परित्यक्तुं सिद्धो भवति तदस्ति भारतम्। तद् वयं भवभूतिं यदा पठामः तत्रापि अस्ति, रामायणे अपि उदाहरणं भवन्तः जानन्ति। स्नेहं दयां च सौख्यं च यदि वा जानकीमपि आराधनाय लोकानां मुञ्चतो नास्ति मे व्यथा इति स्वयं पुरुषोत्तमस्य वचनं वर्तते, मनोभावः। पुनः भारतं तादृशं राष्ट्रं यस्मिन् राष्ट्रे गावः शुष्कानि तृणानि खादन्ति, जलाशयात् जलं पिबन्ति, तस्य प्रतिदानरूपेण अमृततुल्यं मधुरं क्षीरं प्रयच्छन्ति, दुग्धं प्रयच्छन्ति। अतएव अस्य राष्ट्रस्य, न केवलम् अस्य राष्ट्रस्य, सम्पूर्णस्य विश्वस्य गावो मातरः भवन्ति। अतः एतत् उत्कृष्टं चिन्तनं यस्मिन् देशे जातमस्ति तदस्ति भारतम्। अस्तु मित्राणि, भारते बहुविध जीवनमूल्यानां शिक्षणम् अपि अस्माकं गुरुभिः दत्तं वर्तते। किं लौकिकगुरुभिः, परन्तु जगद्गुरु स्वयं एतादृशम् उपदेशं कृतवान् अस्ति, यस्य उपदेशस्य श्रवणेन पापं नश्यति, मनः प्रसन्नं भविष्यति, चरित्रं विकसितं भविष्यति, व्यक्तित्वं विकसितं भविष्यति। तादृशं तत्त्वं जगद्गुरुणा स्वयं भगवता उपदिष्टं वर्तते। भगवद्गीतायां समत्वशिक्षाम् उपदिष्टवान्, कर्तव्यस्य दीक्षाम् उपदिष्टवान्, ज्ञानस्य भिक्षाम् उपदिष्टवान्, शरणागतिम् इति तत्त्वम् उपदिष्टवान्। एतदेव तत्त्वचतुष्टयं भगवान् श्रीकृष्णः अर्जुनं शिष्यरूपेण पुरस्कृत्य उपदिष्टवान् अस्ति लोकाय। एतत् तत्त्वचतुष्टयं यदि वयं स्वजीवने आचरामः, कश्चिदपि मन्दोपि आचरति, तदापि तस्य व्यक्तित्वं विकसितमेव भविष्यति, सः जनः प्रतिष्ठितः एव भविष्यति, नास्ति अत्र संशयः। अतः तादृशं वर्तते अस्माकं भारतं राष्ट्रं, यत्र कर्तव्यस्य दीक्षा, समत्वस्य शिक्षा, ज्ञानस्य भिक्षा, धनस्य भिक्षा विषये न वदति गुरुः, ज्ञानस्य भिक्षां वदति। पुनः शरणागति, यस्य समीपे यः कर्तव्ये सततं जागरूक वर्तते, कर्तव्यस्य आचरणे यः सर्वान् समत्वदृष्ट्या पश्यति, यदि ज्ञानं तस्य नास्ति तर्हि स मानवः पूर्णं न भवति। अतः ज्ञानमपि भिक्षारूपेण गुरुसकाशात् याचनीयं वर्तते।
पुनः शरणागति यदि नास्ति, सरेण्डर्, आत्मसमर्पणं गुरुसमीपे, तदानीं व्यक्तित्वं विकसितं न भवति। अतः एतत् सर्वं शिक्षणं ददाति भारतराष्ट्रं। भारतराष्ट्रे विद्यमानं भगवद्गीता, भारतराष्ट्रे विद्यमानं वेदः, भारतराष्ट्रे विद्यमानं पुराणानि, 18 अथवा 14 विद्याः। 14 विद्या विषये भवन्तः जानन्ति एव। अंगानि वेदश्चत्वारः, मीमांसा न्यायविस्तरः, पुराणं धर्मशास्त्रं च विद्या हि यतः 14 इति। अतः एताः 14 विद्या एव भारतीय ज्ञानं परंपरा इति शब्देन अधिगृह्यन्ते। एतासामेव अधिग्रहणं भवति। 14 विद्यानामेव भारतीय ज्ञान परंपरायाम्। एतद् अतिरिच्य चतुष्षष्टिकलानामपि ग्रहणं भारतीय ज्ञान परंपरायां गृहीतं वर्तते। तत्र किं ज्ञानं यदि द्वितीयं पदं वर्तते भारतीय ज्ञान परंपरा इति ज्ञानमिति, ज्ञानं साक्षात् भगवत् स्वरूपपरकम् एव इति अस्माकम् उपनिषत् साहित्यं कथयति। सत्यं ज्ञानम् अनन्तं ब्रह्म इति साक्षात् उपनिषद् वाक्यं महर्षयः वदन्ति स्म। अतः सत्स्वरूपं, चित्स्वरूपम्, आनन्दस्वरूपं, ज्ञानस्वरूपं यदस्ति तदेव वर्तते परमात्मा, तदेव वर्तते परं ब्रह्म, स एव वर्तते परमेश्वरः, स एव वर्तते अन्तर्यामी, स एव वर्तते जगन्नियन्ता, अखिल ब्रह्मांडपतिः स एव वर्तते। अतः ज्ञानमिति शब्देन साक्षात् अस्माकं बुद्धि भगवत् स्वरूपं प्रति गच्छति। एतत्तु पारमार्थिकम् अर्थं। व्यावहारिकदृष्ट्या तु ज्ञानं बहुविधं भवति। वैषयिकं ज्ञानमेव लोके वयं साधारणतः अवगच्छामः। एवञ्च विज्ञानविषयकज्ञानं भवतु, संस्कृतविषयकज्ञानं भवतु, नाम भाषाविषयकज्ञानं भवतु, अध्यात्मविषयकज्ञानं भवतु, पुनः टेक्नोलॉजी तकनीक विज्ञानं भवतु, एतत् सर्वं ज्ञानमिति लोके वयं चिन्तयामः। तर्हि एतस्य सर्वस्यापि ज्ञानस्य आहरणं, प्राप्तिः, तस्य मूलं कुत्र अस्ति? तत्र भवन्तु धर्मशास्त्रादिकं, भवतु वा पुराणानि, भवन्तु वा दर्शनानि, भवन्तु वा व्याकरणादीनि वेदांगानि, तानि सर्वाणि कस्यां भाषायां लिखितानि सन्ति इति यदा वयं विचारयामः, तस्य मूलं तु सर्वेषां मूलं संस्कृतम् एव अस्ति। पुनः ज्ञान परंपरा अपि अस्माकं भारते सुमहती परंपरा वर्तते। गुरु परंपरा परया इयं भारतीय विद्या परंपरा अद्यापि अनुवर्तते भारतवर्षे। यदा वयं उपनिषद विज्ञानं चिन्तयामः, तत्र गुरुणा विना, गुरुं विना वा ज्ञानं तु न भवति। अतः तत्र उपदेशः श्रूयते, मन्त्रः, तद् विज्ञानार्थं स गुरुमेव अभिगच्छेत्। तर्हि गुरुसमीपं कः गच्छति? यः जिज्ञासु। किमर्थं गच्छति? ज्ञानप्राप्तये। तर्हि ज्ञानस्य भिक्षा गुरुसकाशे करोति शिष्यः। तर्हि यः शिष्यः करोति सः अन्तेवासी इति शब्देन व्यपदिष्टो भवति। इदानीन्तन विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु ये पठन्ति ते अन्तेवासिनः इति शब्देन तेषां व्यवहारः वयं कर्तुं न शक्नुमः। ते छात्राः, एते सीमितकालनिमित्तम् आगच्छन्ति। परन्तु भारतीय ज्ञान परंपरायां या गुरुशिष्य परंपरा वर्तते, ज्ञान परंपरा वर्तते, सा परंपरा तो गुरुशिष्य परंपरया संवर्धिता वर्तते। गुरु समीपे 12 वर्षाणि यावत् शिष्यः तिष्ठति। न केवलं ग्रंथस्थां विद्याम् अधिगच्छति, व्यावहारिकीं विद्यामपि अवगच्छति। अतः अन्तेवासी सः शिष्यः तदानीम् उच्यते। अतः गुरुशिष्य परंपरा या वर्तते अनादिकालतः, उपनिषद साहित्य कालतः, वेद साहित्य कालतः ऐसा परंपरा सुमहती परंपरा वर्तते। या परंपरा केवलं भारते एव अस्ति। भारतात् बहिः विश्वे
कस्मिन्नपि राष्ट्रे नास्ति। अतः विद्यापरंपरा या वर्तते गुरुशिष्य परंपरा द्वारा सा सुमहती परंपरा, न केवलं गुरुशिष्य परंपरा ज्ञान परंपरा या ज्ञान परंपराया भारतीय ज्ञान परंपराया एक अंश गुरुशिष्य परंपरया प्राप्ता विद्या। आधुनिक समाजे अथवा प्राचीन कालं यदि वयं चिन्तयामः तदानीमपि सर्वविषयक ज्ञान परंपरा अस्माकं भारते परिलक्ष्यते स्म। यथा उदाहरणार्थम् अस्माकं राष्ट्रे सुमहती कवि परंपरा वर्तते, अस्माकं राष्ट्रे सुमहती वैज्ञानिक परंपरा वर्तते, विज्ञानिनां परंपरा वर्तते, अस्माकं राष्ट्रे वीरपुरुषाणां परंपरा वर्तते, अस्माकं राष्ट्रे ज्ञानगुरूणां परंपरा वर्तते, अस्माकं राष्ट्रे दीक्षा गुरूणां परंपरा वर्तते, शिक्षा गुरूणां परंपरा वर्तते, तकनीक विज्ञानस्य परंपरा सुमहती परंपरा वर्तते। अतः कस्मिन् सर्वात्मना भारतराष्ट्रं ज्ञान परंपरया एव संवर्धितं वर्तते, येन कारणेन भारतं विश्वगुरुराष्ट्रमिति आख्यायितम् आसीत्, ख्यापितम् आसीत्। अतः एतस्य या ज्ञान परंपरा वर्तते सा सुविशाला ज्ञान परंपरा वर्तते। एतस्य मूलं संस्कृतमेव आसीत्। तद् शास्त्राणि भवन्तु, पुराणानि वा भवन्तु, दर्शनानि वा भवन्तु, भगवद्गीता वा भवतु, धर्मग्रन्थाः वा भवन्तु, महाभारतं वा भवतु, रामायणं वा भवतु, कालिदासीय काव्यानि वा भवन्तु, हर्षस्य श्रीहर्षस्य नैषधादिकं वा भवन्तु, सर्वाणि अपि ज्ञानं परंपरा संबन्धानि पुस्तकानि संस्कृत भाषया एव लिखितानि सन्ति। पुनः संस्कृत विद्या परंपरायामेव ज्ञान परंपरायामेव अखंड भारतस्य परिकल्पना अपि अस्ति। अखंड भारत परिकल्पना कथम् इति कदाचित् जिज्ञासा स्यात् छात्राणां। यस्मिन् राष्ट्रे अस्माकं किमुच्यते पूर्ण मानव निर्माणार्थं शिक्षायाः यद् उद्देश्यं वर्तते, पूर्ण मानव निर्माण मनुर्भव इति शिक्षायाः यत् उद्देश्यं वर्तते, तद् उद्देश्यं पूरयितुं यस्मिन् राष्ट्रे सत्य सनातन धर्मस्य प्रवर्तकाः, वैदिक संस्कृतेः उन्नायकाः, अध्यात्म ज्ञानस्य प्रचारकाः, आत्मकल्याणगुण तत्त्वानाम् उपदेष्टारः आचार्य शंकर सदृशा, मध्व सदृशा, वल्लभ सदृशा, रामानुज सदृशा, विवेकानंद सदृशा महापुरुषा जन्म प्राप्तवन्तः, इमां भारत ज्ञान परंपरां संवर्धितवन्तः। एतैरेव गुरुभिः शास्त्र द्वारा अध्यात्म विद्या परंपरा द्वारा अखंड भारतस्य परिकल्पना कृता। तस्य उदाहरणं साक्षात् स्वयं आचार्य शंकर एव। चतुर्षु दिक्षु चत्वारि पीठानि स्थापितवान्, मठान् अथवा मठाः स्थापितवान्, चत्वारः मठाः स्थापिताः आचार्य शंकरेण। एतत् सर्वं कथम्? एतत् किं भारतीय विद्या परंपरायाः योगदानं नास्ति? एतत् सर्वम् आचार्य शंकर किम् आङ्ग्लभाषां ज्ञात्वा कृतवान् आसीत्? सम्पूर्णं भारतं पदयात्रां कृत्वा अटित्वा तत्र विविधासु दिक्षु चतुर्षु दिक्षु यत् मठं स्थापितवान्, किम् आङ्ग्लभाषायाः बलेन? मूलं यतोहि भारतीय विद्या परंपरायाः सर्वश्रेष्ठं योगदानं यदि अस्ति तदस्ति आचार्य शंकरस्य योगदानं। यत् प्रस्थानत्रय भाष्यं कालजयी कृति वर्तते, कस्मिन्नपि काले तस्याः कृतेः अथवा तासां कृतीनां न कापि न्यूनता केनापि अन्वेष्टुं शक्या। सर्वात्मना परिपूर्णा ताः कृतयः सन्ति। ताः कृतयः कस्यां भाषायां? संस्कृत भाषायामेव। अतः मूलं भारतीय विद्यायाः मूलं संस्कृतं, तच्च संस्कृतम् अखंड भारत परिकल्पने सहकरोति खलु। अनेकतासु एकता प्रतिपादकं यदि अस्ति भाषा काचित् विश्वे,
सा भवति संस्कृतम्। अन्यासु भाषासु कदाचित् एतत् संस्कृतं वर्तते, मया उक्तं भारतीयानां हृदयं विवेकस्य वाणी च वर्तते। ज्ञानस्य भाषा यदि संस्कृतम्, अस्माकं मातृभाषा भवन्ति विज्ञानं, विज्ञानस्य भाषा, ज्ञानस्य भाषा संस्कृतं, मातृभाषाः भवन्ति विज्ञानस्य भाषा। अतः विज्ञानस्य भाषा मातृभाषा, ज्ञानस्य भाषा संस्कृतं यदा भवति तदानीं ज्ञानमत्र हृदयरूपेण यदा स्थितं, तत् कथं भारतीयान् परित्यज्य भारतीयानां भारतीयत्वसिद्धिः भविष्यति। अतः अस्माकम् आत्मनः परिचयार्थमपि संस्कृतमेव मूलं वर्तते। किमुत भारतीयविद्यापरम्परायाः मूलविषये यदा स्वस्य परिचयः संस्कृतेन विना न भवति, भारतीयविद्यापरम्परायाः परिचयः संस्कृतेन विना कथं वा सम्भवेत्। अतः मित्राणि, एतद् अस्माकं या भारतीयविद्यापरम्परा वर्तते, एतस्य यत् उद्देश्यं वर्तते तद् बहुविध उद्देश्य परिपूर्णः वर्तते। बहुविधानि प्रयोजनानि तत्र अन्तर्हितानि सन्ति। अनन्तरं ज्ञानं सर्वस्यापि किमुच्यते, मार्गदर्शकम् अथवा नेत्रं भवति। तत्र सुभाषितकारेण अपि उक्तम् अस्ति, ज्ञानं तृतीयं मनुजस्य नेत्रं समस्ततत्त्वार्थ विलोकितख्यं तेजो अनपेक्षं विगतान्तरायं प्रवृत्तिमत्सर्वं जगत्त्रयेपि। एतस्मिन् संसारे यत्किञ्चित् प्रवर्तते, प्रवृत्ति वा निवृत्ति वा सर्वं दृश्यते, तत्सर्वं ज्ञानकारणेन एव। कदाचित् ज्ञानस्य सदुपयोगं यः करोति सुफलं प्राप्नोति, तस्य दुरुपयोगं यः करोति सः कुफलं प्राप्नोति, सुफलं न प्राप्नोति। स एव निन्दितः भवति, स एव स्वस्य कृते शत्रुः भवति, न तु मित्रम्। अतः ज्ञानं तृतीयं मनुजस्य नेत्रं। ज्ञानं यदा यस्य सकाशे नास्ति सः नेत्रवान् अपि अन्धः एव भवति, यस्य नास्ति सः अन्धः एव। ज्ञानं यस्य नास्ति सः अन्धः एव। अतः भारते प्राप्तजन्म कश्चित् यदि ज्ञानवान् न भवेत्, संस्कृतवान् न भवेत्, शास्त्रवान् न भवेत्, संस्कारवान् न भवेत्, तर्हि किं तेन भारते प्राप्तजन्मना। अतः संस्कृतम् एव अस्माकं प्रतिष्ठायाः मूलम्, अस्माकं किं वदामः जीवनस्य लक्ष्यप्राप्तये अपि उपकरोति। ज्ञानप्राप्तिः संस्कृतद्वारा एव भवितुमर्हति। भारतीय विद्यापरम्परायाः उद्देश्यं ज्ञानप्राप्तिः, पुरुषार्थप्राप्तिः, भक्तेः धार्मिकभावनायाः विकासः, नैतिकतायाः विकासः, व्यक्तित्वस्य विकासः, कर्तव्यपालने अभिनिवेशः, सचरित्रनिर्माणे प्रवृत्तिः, सर्वतोपरि राष्ट्रस्वाभिमानः। एतत् सर्वं भारतीयविद्यापरम्पराद्वारा एव, ज्ञानपरम्पराद्वारा एव भवति। तर्हि भारतीयविद्यापरम्परा मध्ये मया उक्तं 14 विद्या, एतत् अतिरिच्य अपि 64 कलाः सन्ति। पुनः इदानीम् आधुनिकदृष्ट्या चिन्तयामः चेदपि आयुर्विज्ञानं भवतु, कृषिविज्ञानं भवतु, शिल्पविज्ञानं भवतु, स्थापत्यविज्ञानं वा भवतु, तत्सर्वमपि यदा प्राचीनपरम्परां वयम् ऐतिह्यं पश्यामः, तेषामपि यद् ये मूलग्रन्थाः, तेपि मूलग्रन्थाः कृषिपराशरः भवतु वा, रसायनशास्त्रप्रतिपादकं तत्त्वं वा भवतु, तेषां मूलग्रन्थाः सर्वेपि आयुर्वेदस्य वा सर्वस्यापि मूलग्रन्थाः संस्कृतभाषया एव उपनिबद्धाः सन्ति। अनन्तरं भाषान्तरेषु, परन्तु तस्य मूलं संस्कृतभाषया एव। यदि कश्चित् संस्कृतं सम्यक् जानाति, आत्मानं जानाति, यदि आत्मानं जानाति, भारतीय विद्यापरम्पराम् अधिगन्तुम् अवगन्तुं समर्थो भवति। अतः अस्य मूलं वर्तते संस्कृतमेव, अत्र संशयः न कर्तव्यः। अतः संस्कृतविषये अस्माकं रुचिः भवेत्। किमर्थं पठनीयं संस्कृतं? संस्कृते अस्ति सदाचारः, संस्कृते च अस्ति प्रतिष्ठा, संस्कृते तु सुसंस्कारः,
तस्मात् पठेम संस्कृतम्। अतः भारतीय विद्या परंपरायाः सम्यक् ज्ञानार्थम् अस्माकं भारतीय ज्ञान परंपरायाः संवर्धनार्थं मूलं यद् वर्तते संस्कृतं तत् अवश्यम् अस्माभिः पठनीयं वर्तते, ज्ञातव्यं वर्तते। अनन्तरम् अस्माकम् उपरि ऋणत्रयं जन्म समानान्तरम् आगतम् अस्ति। अस्मिन् संसारे यदा अस्माभिः जन्म प्राप्तं तत् समानान्तरं ऋणत्रयेण ग्रस्ताः वयम्। अतः भारतीय विद्या परंपरा द्वारा संस्कृत ज्ञान द्वारा ऋणत्रयतः विमुक्तिरपि अपेक्षिता वर्तते। अतः ऋणत्रयात् मुक्तिः यदि अपेक्षते तर्हि पठनीयं वर्तते संस्कृतं, ज्ञातव्या वर्तते भारतीय ज्ञान परंपरा। श्रमः तस्मिन्नेव क्षेत्रे करणीयं वर्तते। अपि च संस्कृतम् इत्युक्ते केवलं प्राचीनभाषा देवभाषा इति न, आधुनिकी भाषा वर्तते, वैज्ञानिक भाषा वर्तते, भारतीय ज्ञान परंपरायाः भाषा वर्तते, अस्माकं राष्ट्रस्य गौरवभूता भाषा ऐसा वर्तते। अतः इयं भाषा सर्वतोपरि वर्तते। यस्यां कस्यामपि भाषायां कदाचित् सीमा स्यात्, परन्तु यथा अनन्तस्वरूपं भगवान् वर्तते तथैव संस्कृतस्यापि स्वरूपम् अनन्तस्वरूपम्। महाभारत्याः यथा स्वरूपम् अनन्तरूपं तथैव संस्कृतस्य भारतीय विद्या परंपरायाः अपि रूपम् अनन्तरूपं वर्तते। अतः किञ्चित् अत्र संस्कृतस्य विषये अस्माकं निष्ठा भवेत्, संस्कृतस्य प्रचार प्रसारः भवेत्। केवलं सप्ताह उत्सव अस्ति इत्यतः न, आजीवनं संस्कृतम् अधीतवताम् अस्माकम् इदमेव कर्तव्यं भवेत् यत् संस्कृतभाषायाः भारतीय ज्ञान परंपरायाः यावत् जीवं यावत् शक्यम् अधिकाधिक संक्रमणस्य कृते अस्माकं समयः देयः भवति अस्माभिः। तदानीमेव एषा ऋषिपरंपरा, गुरुपरंपरा, ज्ञान परंपरा, विज्ञान परंपरा, संस्कार परंपरा सर्वाः परंपराः संवर्धिताः भविष्यन्ति। अस्माभिः अस्माकं राष्ट्रस्य पुनः विश्वगुरुराष्ट्रं भविष्यति अथवा ज्ञानगुरुराष्ट्रं भविष्यति इति नास्ति संशयः। केवलम् इतः परं किञ्चित् भारते या ज्ञान परंपरा आसीत् तद् मया सामान्येन संकेतरूपेण एव उक्तः वर्तते। अत्र गुरूणामपि अस्मिन् सन्दर्भे अस्माकं महद् योगदानं वर्तते। अतः गुरुवन्दनं, गुरुषु अभिमानः अवश्यं सर्वदा भवेत्। पुनः एकविज्ञानेन सर्वविज्ञानमिति यत् ज्ञानं सूचयति, यत् तत्त्वं ददाति तदस्ति कुत्र? संस्कृते एव अस्ति। अतः ज्ञानं यदि प्राप्तव्यं, गुरूणां सकाशे गन्तव्यं, तत्र पुनः संस्कृतमेव पठनीयं। संस्कृतद्वारा एव अस्माकं ज्ञानं दृढं भविष्यति। अस्माकं ज्ञान परंपरायां प्रथम गुरुः माता वर्तते, तदनन्तरं पिता वर्तते। अतः कवि कालिदासः जगतः पितरौ वन्दे इति वागार्थ इव संपृक्तो इदानीं मंगलाचरणे उक्तम्। अतः तत्र पितरौ इति प्रथमतः माता पितरोः परमेश्वररूपेण तत्र परिकल्पना कृता। परन्तु विद्या विषये यदा चिन्तयामः अस्माकं प्रथम विद्यागुरु माता भवति, तदनु पिता भवति, विद्यालयेषु गुरुः भवति, महाविद्यालयेषु अध्यापकाः भवन्ति, विश्वविद्यालयेष्वपि अध्यापकाः भवन्ति। परन्तु सर्वस्यापि गुरोः गुरुः कः वर्तते? जगद्गुरुः भवति, सद्गुरुः भवति, आचार्य शंकर सदृशः, आचार्य भगवान् श्रीकृष्ण सदृशः गुरवः भवन्ति। अतः गुरु जीवने गुरोः महत्वपूर्णं स्थानमस्ति। भारतीय विद्या परंपरायाः प्रचारे प्रसारे संवर्धने उन्नयने
सर्वत्र गुरोः भूमिका वर्तते। अतः गुरुविषये अपि अस्माकम् अभिमानम्, अस्माकं प्रीतिः, भक्तिः अवश्यम् अविरतं भवेत् इत्येव अस्माकं चिन्तनं स्यात्। अनन्तरं भारतं विकसितं राष्ट्रं भविष्यति इति यत् चिन्तनं वर्तते भारतस्य माननीय प्रधानमन्त्रिणः नरेन्द्र मोदी महोदयस्य, तत्रापि अस्माकं किञ्चित् सहयोगस्य अपेक्षा वर्तते। संस्कृत विश्वविद्यालयस्य, संस्कृत छात्राणां, संस्कृत अध्यापक मित्राणामपि कथं विकसितं भविष्यति यदि वयं संस्कृतम् आधुनिक विषयैः सह, प्रबन्धनविद्यया सह, विधिविज्ञानेन सह, राजनीतिविज्ञानेन सह, सामाजिकविज्ञानेन सह संस्कृतस्य अन्तःसम्बन्धविषयकं कार्यं वयं कारयामः। तस्मिन् विषये परिसंवादादिकं शोधकार्यादिकं यदि अधिकाधिकं कुर्मः तथापि सोऽपि कश्चन उपकारः संस्कृतविश्वविद्यालयपक्षतः भविष्यति विकसितभारतनिर्माणे इति अहं चिन्तयामि। यतोहि विकसितभारते भारतस्य मूलमपि संस्कृतमेव वर्तते। भारतीयविद्यापरम्परा, ज्ञानपरम्परायाः मूलं यदा संस्कृतं, तर्हि भारतस्य, विकसितभारतस्य मूले अपि संस्कृतमेव अनिवार्यम् अस्ति इति मम चिन्तनम्। अहम् एतावत्पर्यन्तं मां भवन्तः धैर्येण श्रुतवन्तः, मां किञ्चित् वक्तुम् अवसरं दत्तवन्तः। अतः अहं विश्वविद्यालय आचार्य चरणान् अभिनन्द्य कृतज्ञतां च समर्प्य विश्वविद्यालयस्य सर्वेभ्यः अध्यापकमित्रेभ्यः अभिनन्दनं संसूच्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः आचार्य चरणाः। भवताम् उपदेशेन आशीर्वचोभिः वयं कृत्कृत्य भवन्तः अस्माकम् अभ्यर्थनाम् अङ्गीकृत्य मुख्य भाषणं प्रदत्तवन्तः। आचार्याणाम् अहं हार्दम् अभिनन्दनं करोमि। सम्प्रति अध्यक्षीय उद्बोधनाय अस्माकं परम श्रद्धेयान् आचार्यान् आचार्य विजय कुमार मेनन महाशय सादरं निवेदयामि। अवंतिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकाल मृत्यो परिरक्षणार्थं वंदे महाकाल महासुरेशम्। जनाक्षर समाम्नाय मतिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। संस्कृत महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालय अंतर्गत संस्कृत शिक्षण प्रशिक्षण ज्ञान विज्ञान संवर्धन केन्द्रेण आयोजितः अयं संस्कृत सप्ताह समारोह कार्यक्रमः अद्य चतुर्थ दिवसः। चतुर्थेस्मिन् दिवसे अस्माकं व्याख्यान शृंखलायाम् अस्माकं निमन्त्रणं स्वीकृत्य अत्र उपस्थाय अत्यन्तं महत्वपूर्णं ज्ञानवर्धकं च विवरणं दत्तवद्भ्यः परमादरणीयेभ्यः अस्माकं मित्रवर्येभ्यः प्रोफेसर सुकांत कुमार सेनापति महोदयेभ्यः माननीयाः कुलपतयः सोमनाथ संस्कृत विश्वविद्यालयः वेरावलम् तेभ्यः कार्तज्ञं विनिवेदयामि। अत्र अस्माकं व्याख्यानानि वस्तुतः भिन्न भिन्न संस्कृत भाषा एवं तस्मिन् अंतर्गत विषयाणां च आधारिता व्याख्यानमाला चलति। प्रथम दिवसे वयं संस्कृतं नाम दैवी वाक् इति विषयं स्वीकृतवन्तः। द्वितीय दिवसे संस्कृत भाषा संरचनायां तत्र समाजसङ्कल्पः इति विषयः स्वीकृतः। अद्य तु अस्माकं विषयः अस्ति भारतीय ज्ञानपरम्परायाः मूलं
संस्कृतम् इति अस्ति। भारतीय ज्ञानपरम्परायाः मूलं संस्कृतम् इत्युक्ते तत्र अस्य अर्थः द्विधा चिन्तनीयः। एकं तु तत्र मूलविषयाः भवन्ति, ते विषयाः संस्कृतभाषया संस्कृतभाषाधारेण रचिताः ग्रन्थाः सन्ति। यदा वयम् आधुनिककाले कोर् सब्जेक्ट् इति वदामः, कोर् विषयः। यदा भारतीयज्ञानपरम्परायाः ग्रान्थिकी परम्परा या अस्ति सा परम्परा, तत्रापि विशेषतया सनातनधर्मपरम्परा इत्युक्ते आस्तिकविषयाः। तत्र आस्तिकविषयेषु तत्र कोर् सब्जेक्ट्स् इति वयं वदामः, तदत्यन्तं प्रसिद्धमस्ति। 14 विद्यास्थानानि इति वयं यत् कथयामः, पुराणन्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः वेदास्थानानि विद्यानां धर्मस्य च 14 इति प्रसिद्धं वाक्यमेतत्। ते मूलतः ते विषयाः संस्कृतभाषया एव रचिताः इति तु सत्यमेव सर्वविदितमस्ति। तर्हि एकया दृष्ट्या मूलज्ञानम् इति संस्कृतेन, तत्रापि वैदिकसंस्कृतमपि अस्ति, लौकिकसंस्कृतमपि अस्ति इति एकः विषयः। द्वितीयः विषयः इत्युक्ते एवमेव इतरविषयाः अपि सन्ति, ते अपि संस्कृतमूलविषयाः भवन्ति। तदपि अस्माभिः इदानीम् आचार्यैः सूचितं। तत्र किं वदामः वयं, बेसिक् अण्ड् अप्लैड् सैन्सस् इति भवति। यदा गणितविषयः, वानशास्त्रविषयः, प्लाण्ट् सैन्सस् इति भवन्ति, यदा तादृशविषयाः भवन्ति। तत्सर्वं वस्तुतः तत्र संस्कृतभाषया रचिताः विषयाः यथेष्टं वयं तत्र मूलविषयान् वयं दृष्टुं। BCE इति बिफोर् करण्ट् इयर् इति 300तः आरभ्य 500 पर्यन्तं ये ग्रन्थाः आगताः, ये विषयाः चर्चिताः, तत्र वेदाङ्गज्योतिषतः आरभ्य बृहत्संहिता पर्यन्तं, यदा मनुस्मृतिः वा भवतु, शिल्पसूत्राणि भवतु, सुश्रुतसंहितादयः भवन्तु, अर्थशास्त्रम्, एतत् सर्वं वयं पश्यामः, टेक्निकल् लिटरेचर् भवन्ति, ते सर्वं वस्तुतः संस्कृतभाषया लिखिताः भवन्ति। आर्किटेक्चर्, आल्केमी, एस्थेटिक्स्, काव्यास्, आर्ट्स्, सैकालजि, एतत् सर्वं तत्र अस्ति। परन्तु सर्वं वस्तुतः लिखितम् अत्र अस्ति चेदपि बहुशः विषयाः विस्मृतप्रायाः अथवा अनधीताः ग्रन्थाः इव तिष्ठन्ति इति एकः विषयः। तद् मा भवतु अग्रे इति कृत्वा एतादृशविषयाणां चयनम् अस्माकं लक्ष्यम्। कारण वारं वारं वयं समाजे एतदेव कारणम्। अत्र एतद् भारतीयज्ञानपरम्परायाम् एतत् सर्वमस्ति, तदर्थं संस्कृतम् अपेक्षितं, तदर्थं संस्कृतं पठनीयम् इति वारं वारं वयं तद् वदामः चेत् केचन पुनः तत् पठितुम् आगच्छन्ति। अदर् धार्मिक् ट्रेडिशन्स् इत्यपि भवति, अर्थात् सनातनधर्म इतर परम्पराः भवन्ति, ये नास्तिकपरम्पराः भवन्ति, बौद्धदर्शनादिकं भवन्ति, तत्रापि अत्यन्तमहत्त्वपूर्णग्रन्थाः तैरपि रचिताः। तेषु अपि बहवः ग्रन्थाः तत्र संस्कृतभाषायाम् अपि उच्यन्ते। अर्थात् केवलम् आस्तिकदर्शनानां स्थितिः इति न। यदा उदाहरणाय यदा वयं वदामः नागार्जुनस्य रसरत्नाकरादिग्रन्थाः अथवा एवं गणितानुयोग इत्यादि ग्रन्थाः, बहवः ग्रन्थाः, अनुयोगद्वारसूत्र इत्यादि बहवः ग्रन्थाः सन्ति। नास्तिकैः अपि रचिताः ग्रन्थाः सन्ति संस्कृतभाषायां। तर्हि तत्र कोर् सब्जेक्ट्स् मध्ये इतरविषयेषु, वैज्ञानिकविषयेषु, तदनन्तरं पुनः नास्तिकपरम्परायां वयं सर्वत्र पश्यामः, सर्वत्र रचनाः संस्कृताधारिताः इति। किमर्थम् इत्युक्ते तस्य अभूतपूर्वं तस्य एकं कारणं भाषायाः सुदृढता इति अस्ति। भाषायाः दृढता इति तस्यां रचनायाः कारणम् एकम्। एषः एकः विषयः मूलम् इति
मूलमिति तया तस्यां भाषायां रचिताः ग्रन्थाः अथवा परम्परा इति मूलमिति एकम्। परन्तु वयं पश्यामः भारतीयज्ञानपरम्परायाः मूलं संस्कृतम् इत्यस्य अपरमेकं व्याख्यानं वयं पश्यामः। प्रादेशिकभाषासु अथवा प्रादेशिकभाषासु प्रचलिताः विषयाः, रचिताः विषयाः, काव्यनाटकादिकं भवतु, ज्ञानविज्ञानपरम्परायाः विषयं भवतु, तत्सर्वत्रापि संस्कृतं मूलं। भवन्तः पश्यन्तु, यदा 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 मूलसंस्कृते रचितः ग्रन्थः वाल्मीकिरामायणं, तं वाल्मीकिरामायणम् आधारीकृत्य मूल कति प्रदेशेषु, कति भाषासु, कति ग्रन्थाः कृताः सन्ति। तर्हि तेषामपि मूलं किमस्ति? संस्कृतमेव अस्ति खलु। कारणं संस्कृतभाषायां रचितम् रचितः इतिहासः महाभारतम्। महाभारतम् उपजीव्य कति ग्रन्थाः कति भाषासु रचिताः सन्ति। तर्हि तत्रापि मूलं संस्कृतमेव अस्ति। एवं वयं पश्यामः बहुषु विषयेषु, काव्यमिति न वदामि, काव्यं नाटकमिति न वदामि, दर्शनादिविषयेषु अपि अहम् उदाहरणानि महोदय दर्शयितुं शक्नोमि। कारणं शङ्कराचार्यादि तत्र आचार्याः, तेषाम् अद्वैतवेदान्तादि रामानुजादीनां विषय इत्यादि आधारीकृत्य प्रादेशिकभाषासु कति ग्रन्थाः आगताः, तस्यापि मूलं संस्कृतमेव अस्ति। तर्हि मूलमित्यस्य व्याख्याम् अहम् उभयथा पश्यामि। एकं तु ये ग्रन्थाः स्वयं संस्कृतभाषायां रचिताः ग्रन्थाः, तादृशी ज्ञानपरम्परा। अपरं तु तां ज्ञानपरम्पराम् आश्रित्य विविधेषु प्रभागेषु, विविधेषु प्रान्तेषु, भिन्नभिन्नासु प्रादेशिकभाषासु रचिताः ग्रन्थाः, तेषामपि मूलं तु संस्कृतमेव अस्ति। तर्हि वयं पश्यामः चेत् एतद्द्वयमपि वयं स्वीकृत्य पश्यामः चेत् एतत् संस्कृतमूलं विहाय वस्तुतः भारते एव किमपि नास्ति इति। समग्रस्य भारतज्ञानपरम्परायाः आधारः संस्कृतभाषा एव अस्ति इति मम कथनस्य आशयः। एवमेव भवन्तः एतदपि पश्यन्तु, यदा यदा अलिखितविषयाः भवन्ति, ओरल् ट्रेडिशन्स् भवन्ति, तत्रापि संस्कृतस्य प्रभावः भवितुम्। तत्रापि वयं सूक्ष्मं गत्वा पश्यामः, तत्रापि केन केन प्रकारेण संस्कृतमूलत्वं वयं तत्रापि द्रष्टुं शक्नुमः। तर्हि एवं भारतस्य मूलतः देशी मार्गी इति उभयत्रापि, अर्थात् मार्गी इति यदा यदा क्लासिकल् लिटरेचर् इति यद्वयं वदामः तत्र, अनन्तरम् अपरं तु देशी इति वदामः, नान् ट्रेडिशनल् इति वयं वदामः, फोक् इति वयं वदामः, प्रादेशिकभाषासु लिखिताः ग्रन्थाः इति वयं वदामः। उभयत्रापि महान् प्रभावः द्रष्टुं शक्यते। तस्य मूलाधारः तत्रैव वयं द्रष्टुं शक्नुमः। भवन्तः पश्यन्तु, यदा यदा उदाहरणाय भवन्तः अलङ्कारशास्त्रम् इति अस्ति अस्माकम्। अलङ्काराः भवन्तः वदन्तु, संस्कृत अलङ्कार छन्द आदिविषयाः यदा संस्कृते नास्ति चेत् कस्य प्रादेशिकभाषायाम् इतोपि स्वतन्त्रं तद् द्रष्टुं शक्यते। एते एव वृत्तानि तत्र भवन्ति, एते एव अलङ्काराः तत्र भवन्ति, कदाचित् तस्य विवरणं प्रादेशिकभाषासु भवति, तावदेव अस्ति। एवम् इतर सर्वेषु विषयेषु वयम् एतत् द्रष्टुं शक्नुमः। तर्हि संस्कृतभाषायाः महत्त्वमिति वयम् एतत् पश्यामः, स्वयं तत्र रचिताः ग्रन्थाः, अनन्तरम् इतरभाषासु रचितानां ग्रन्थानां पोषयित्री च संस्कृतभाषा अस्ति। इतरभाषा संवर्धिकापि संस्कृतभाषा अस्ति। तेन संस्कृतभाषायाः संरक्षणेन, संस्कृतभाषायाः अधिकप्रचारेण, संस्कृतभाषायां रचितानां विषयाणां परम्परायाः प्रचारः भवति। तेन सह इतरभाषासु रचितानां विषयाणां, कृतानां विषयाणामपि तत्र अधिकप्रभावः भवति, प्रचारः। उभयतापि तस्य सिद्धिः भवति इति मम आशयः एवमस्ति। तर्हि भारतीयज्ञानपरम्परायाः इति अखिलं वस्तुतः अखिलं चित्रं संस्कृत आधारितमस्ति इति अस्मिन् सन्दर्भे अहं सूचयितुम् इच्छामि। तस्मात् अयं विषयः अत्यन्त
अत्यन्तं गौरवास्पदः विषयः अस्ति। भारतीयज्ञानपरम्परायाः मूलं संस्कृतमिति तत्र नास्ति सन्देहलेशोऽपि। अस्मिन् सन्दर्भे किञ्चित् वक्तुम् अवसरं दत्तवन्तः। अधिकं न वच्मि। आचार्येण सम्यक् प्रतिपादितः विषयः। तेन अहम् एतावदेव उक्त्वा मम वाक्यानां मम वचनानाम् अहमत्र विरामं करोमि। सर्वेभ्यः पुनरेकवारं संस्कृतसप्ताहस्य शुभकामनाः। ये अस्माकं मित्राणि राज्यस्य इतरभागेभ्यः अत्र संलग्नाः सन्ति तेभ्यः अपि मम पक्षतः अभिनन्दनानि शुभकामनाः। विशेषतया आचार्येभ्यः कार्तज्ञं विनिवेद्य अहमत्र समापयामि। जयतु संस्कृतं, जयतु भारत। धन्यवादाः आचार्यचरणानाम् अध्यक्षीय उद्बोधनेन वयं समेपि उपकृताः। आचार्याणां मार्गदर्शने एव संस्कृतसप्ताहे नाना प्रकारकाः कार्यक्रमाः केन्द्रेण सञ्चाल्यते। आचार्याणाम् अभिनन्दनं धन्यवादं च भूत्वा सम्प्रति औपचारिकरूपेण आभार व्यक्तीकर्तुं विजय कुमार महोदयान् वास्तुविभागीय प्राध्यापकान् निवेदयामि। नमो नमः। श्री गुरु चरण कमलेभ्यो नमः। महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयस्य संस्कृत शिक्षण प्रशिक्षण ज्ञान विज्ञान संवर्धन केंद्र द्वारा आयोज्यमाने अस्मिन् कार्यक्रमः अयं संस्कृत सप्ताह समारोहस्य अवसरे अत्र आयोज्यमानः। अस्मिन् व्याख्यान कार्यक्रमे अस्माभिः सम्प्राप्ताः मुख्य वक्तारूपेण अस्माभिः सम्प्राप्ताः आचार्यचरणाः महान्तः दार्शनिकाः श्री सोमनाथ संस्कृत विश्वविद्यालयस्य यशस्विनः कुलपतयः, संस्कृत अनुरागिणः, संस्कृत मातु सेवकाः आचार्यचरणाः प्रोफेसर सुकांत कुमार सेनापति महाभागाः आचार्याः अत्र भारतीय ज्ञान परंपरायाः मूलं संस्कृतम् इति विषयम् अभिलक्ष्य अस्मान् उद्बोधितवन्तः। एतदर्थम् अहम् आचार्याणां चरणकमलयोः प्रणामाञ्जलिं वितीर्य मत्पक्षतः विश्वविद्यालय पक्षतः केन्द्र पक्षतः हार्दं धन्यवादं करोमि, कार्तज्ञं च बिभर्मि। अस्मिन् व्याख्यान कार्यक्रमे अस्माकं मध्ये विराजमानाः सन्ति अध्यक्षरूपेण विश्वविद्यालयस्य कुलगुरवः, अस्माकम् आधारभूताः, अस्माकं मार्गदर्शकाः, सदैव संस्कृतकार्यरताः संस्कृत चिन्तकाः अस्माकं कुलगुरवः प्रोफेसर विजय कुमार सीजी वर्याः महोदयानां हार्दं धन्यवादं विज्ञापयामि। अस्य संस्कृत शिक्षण प्रशिक्षण ज्ञान विज्ञान संवर्धन केन्द्रस्य निर्देशकाः येषां संयोजने अयं कार्यक्रमः अयं संस्कृत सप्ताह समारोहस्य अवसरे अयं व्याख्यान कार्यक्रमः सततं चलति, संयोजने चलति। एतादृश अस्माकं विभागाध्यक्षाः व्याकरण विभागाध्यक्षाः डॉक्टर अखिलेश द्विवेदी वर्याः महोदयानामपि हार्दं धन्यवादं करोमि। अस्य विश्वविद्यालयस्य तत्तत् विभागाध्यक्षाः डॉक्टर विशिष्ट संस्कृत विभागाध्यक्षा महोदया डॉक्टर पूजा मनमोहन उपाध्याय, अन्य ज्योतिर्विज्ञान विभागाध्यक्षा डॉक्टर शुभम सर महोदयाः, वास्तु विभागाध्यक्षाः, ज्योतिष विभागाध्यक्षाः, सर्वेभ्यो एकतन्त्रेण धन्यवादं विज्ञापयामि। अस्य कार्यक्रमे संवेताः सन्ति अस्माकं मध्ये, यथा संतोष पंड्या महाभागाः, मंजूश्री महोदया, स्वाति के धर्म महोदया, विभा क्षीर सागर महोदया, गुंजन पाठक महोदया, सोमनाथ शिंदे महोदयाः, अदिति सामंत महोदयाः, सर्वेभ्यो धन्यवादं बिभर्मि। एवं अस्माकं मध्ये छात्राः, शोधछात्राः, तेभ्यः सर्वेभ्यो धन्यवादं वितनोमि। अथ च अत्र कुशल
संचालक महोदयः डॉक्टर दिनेश महोदयः तेभ्यो धन्यवादम् अहं विज्ञापयामि। अन्य ये मंगलाचरणं कृतवन्तः, लौकिकमङ्गलाचरणं कृतवन्तः, वैदिकमङ्गलाचरणं कृतवन्तः, तेभ्यो सर्वेभ्यः पुनः एकवारं सर्वेभ्यो धन्यवादं विज्ञापयामि। इत्युक्तं विरमामि। धन्यवादः। धन्यवाद विजय महोदयाः। कल्याणमन्त्रेण सह सभां समापयामः वयम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। पुनः एक बारं सर्वेभ्यो नमस्कारः। जयतु संस्कृतं, जयतु नमो नमः।